ॐ प्रणम्ये शिरसा देवा गौरीपुत्र विनायक भक्ता वाचा स्वरे नित्या आयुः कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयक तृतीयं कृष्णपिङ्गाक्ष गजवक्त्रं चतुर्थक लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तथाष्टम नवमं भालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशे तु गजानना द्वादशे तानि नामानि त्रिसन्ध्याय पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्या धनार्थी लभते धन पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गति। जपेत् गणपति स्तोत्र षड्भिर्मासो फलं लभे संवत्सरेण सिद्धिं च लाभते नात्र संशया। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पये तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः। श्रीनारद पुराणे संकटनाशनाम्ने गणपति स्तोत्रं गजाननार्पणमस्तु। मंगलमूर्ति मोरया, गणपति बप्पा मोरया।